नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति. When the seer beholds no agent other than the gunas and knows him who is higher than the gunas, he knows, he attains to my being. Na anyam gunesha kartaram, not others than the gunas agent kartaram, yadaha, when drashtaha anupashyati, the seer beholds gunebhyaha, then the qualities, cha param गुणेभ्यः च परं द्रष्टा अनुपश्यति param higher वेत्ति मद्भावं my being सः अधिगच्छति he attains सः अधिगच्छति कः गुणेभ्यः द्रष्टा अनुपश्यति सः. When the seer beholds no agent other than the gunas and knows him who is higher than the gunas, he attains to my being. न अन्यं गुणेभ्यः कर्तारं यदा द्रष्टा अनुपश्यति गुणेभ्यः च परं वेत्ति मद्भावं सः अधिगच्छति. नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति. नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति.